श्रीहरिः श्रीविष्णुसहस्रनामस्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओं श्री परमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ओं विश्वं विष्णुरष्टकारो भूतभव्यभवत्प्रभुः भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी चेतुरग्नोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोऽपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्तष्टा स्थाविष्टः स्थावरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतास्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः पितरात्मवान् सुरेशः शरणं शर्म विश्वरिताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः ऋषाकपिर्मी आत्मा सर्वयोगविनिःसृतः वसुसमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो भौशिरा बभुर्विश्वयोनिः शुचिश्रावः अमृतः शाश्वतः ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्वान्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्ट्रः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनरसुः उपेन्द्रो वामनः परांशुरमोघः शुचिरोर्जितः अतीन्द्रः संग्रहः सर्गोद्धतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुतिः अनिर्देशोपः श्रीमान् मे आत्मा महादृध्रु महेश्वासो महीभर्ता श्रीनिवासः सुतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः रीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमां स्थिरः अजो दुर्मषणः शास्ता विश्वतात्मा सुरार्यः गुरुर्गुरोत्तमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषः त्रग्वे वाचस्पतिर्द्वारधीः अग्रणिर्ग्रामणीः श्रीमन्यायो नेता समीरणः सहस्रमूर्ध्रा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वही नरलिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृगुशुभुगुभुः सत्कर्ता सत्रुतः साधुर्जुर्नारायणनरः असंख्येयो परमेयात्मा विशिष्टः शिष्टपृचुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः ऋषाहि ऋषभो विष्णुर्षपर्वा ऋषोदरः वर्धनोर्धमानच्च विविक्तः श्रुतिसागरः
सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो धिसिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्कराद्युतिः अमृतांशूद्भवो भानुः शशाबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पवनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकुत्कार्ता विश्वभावुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निद्राधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो रदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मिनभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षरुद्धोर्धात्मा महक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्नमृत्युञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान्मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गहः व्यवसायो स्थानः संस्थानः स्थानदो ध्रुवः परधीः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयोन्नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामोऽश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमोऽयम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टो भूर्धर्मयुपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः सनीहनः यज्ञैज्यो महेज्यश्च कतुः सत्रं सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्दारणः स्वापनः स्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरं क्षरम् अविज्ञाता सहस्रांशुर्विधाता कुतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दशार्हिः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधनन्तात्मा महोदधिशोऽन्तकः अजो महार्हिः स्वाभाव्योजितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः पुष्कराक्षो महामनाः
भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सैट्नुर्गतिसत्तमः सुधन्वकण्डपरुषुर्दारुणो द्रोणप्रदः दिविस्पृक्सरो दृग्व्यासो वाचस्पत्र्यो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं भेषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्ष्याः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः चतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतचक्षुर्णीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मा निर्चितः कुम्भो शुद्धात्मा शोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशो पुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोर्गः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुसमना हविः सद्गतिः सत्रुतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकर्मूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किम् एतत्पदमन्युत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरः विषमः शून्यो घृतशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजोर्षो धृतिधरः सर्वक्षत्रभृतांवरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्वः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभः सुलोचनः अर्को वाजसनः शृंगे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतोपः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः न्याग्रो धोदुम्बरो शत्रुचणुरान्ध्रनिशोदनः सहस्रार्चिः सप्ताजिह्वः सप्तैधः सप्तवाहनः अमूर्तिरणघो चिन्त्यो भयकृद्भयनाशनः
अणुभृत्कृशः स्थूलो गुणनिर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्रग्वांशोंशोर्धनः भारवृत्खातीतो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैतादमः अपराजितः सर्वसाहो नियन्ता नियमो यमः सत्त्वात्मात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होरिः प्रियाकृत्वेति वर्धनः विहासगतिर्ज्योतिः सुरुचिर्भुगुवुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुद्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामश्री लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रेजितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सह प्रजागरः ऊर्ध्वगः सप्तथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युचरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्ध्यज्ञकृध्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृध्यज्ञभुयमन्नमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः त्रष्टा क्षितीशः पापनाशनः शङ्खाभृडुन्दकी चक्री शाङ्गधन्वगदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः कृष्णार्पणमस्तु कृष्णार्पणमस्तु कृष्णार्पणमस्तु। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। ओम श्री राघवेन्द्राय नमः। ओम श्री राघवेन्द्राय नमः। ओम श्री राघवेन्द्राय नमः।